तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति। इदानीम् अग्रिमसूत्रम् अग्रे विद्यमानसूत्रं हलन्त्यम् उपदेशान्त्यं हल इत्स्यात् इत्यादि अभवत्। तत्र उपदेशः आद्योच्चारणम् इत्यस्ति। उपदेशः आद्योच्चारणं नाम आद्यानाम् उच्चारणम्। आदौ भवाः आद्याः। आद्याः के ते? महर्षि पाणिनिः, कात्यायन ऋषिः एवं पतञ्जलि ऋषिश्च। एतेषाम् उच्चारणम् आद्योच्चारणं भवति इत्यभिप्रायः। ततः अण् अच् इत्यादि संज्ञा सिद्धौ इति। अत्र कश्चन विशेषः वर्तते। ऐवुण् ऋक् इत्यादि सूत्राणां मध्ये कश्चन विशेषः। तत्र पश्यन्तु, यद्यपि हयवरट् इति सूत्रं वर्तते, हयवरट् इति, तत्र हकारस्य ग्रहणं कृतं वर्तते। हकारः तत्र विद्यते। एवमेव हल् इत्यत्रापि हकारः विद्यते। तथा च वर्णानां मध्ये हकारस्यैव द्विवारम् उच्चारणं कृतं वर्तते। हयवरट् इत्यत्रापि हकारः विद्यते। एवम् अन्तिमसूत्रं विद्यते हल् इति। तथा च हकारस्य द्विवारम् उच्चारणं कृतं वर्तते। कुतः? कस्मात् कारणात् इति प्रश्नः। तत्र अयम् अभिप्रायः, भोः, यदि वयं प्रथमम् अर्थात् हयवरट् इत्यत्र सूत्रे हकारस्य ग्रहणं न कुर्मः चेत् तर्हि किं स्यात्? तर्हि उदाहरणार्थम् अर्हेण इति अर्ह शब्दः वर्तते। अर्हः इति शब्दः, अर्हः, अर्हौ, अर्हाः इति। तत्र तृतीया विभक्तिः अर्हेण इति भवति। अर्हेण इत्यत्र तावत् तत्र अर्ह इन इत्यवस्थायाम् अर्हेण इति भवति। तत्र टाङ् असिङसाम् इनात् स्याः इति सूत्रं वर्तते। तेन इन इति प्रत्ययः भवति। तत्र अर्ह इन अर्हेण इत्यवस्थायां नकारस्य त त द ध न इति नकारस्य णत्वं विधीयते। केन सूत्रेण? अट् कुप्वाङ् नुं व्यवायेपि इति। तत्र किं वक्ति? अट् कवर्ग पवर्ग नुम् एतैः व्यस्तैः यथासम्भवं मिलितैश्च रसाभ्यां नस्य णः स्यात् इति। तत्र अर्हेण इत्यत्र हकारस्य व्यवधानं वर्तते। हकारस्य व्यवधाने अपि तस्य णत्वं भवितव्यं। तदर्थम् अत्र इदानीम् अट् नाम अट् वर्णानां मध्ये हकारस्य यदि पाठः न भवति तर्हि अर्हेण इत्यत्र णत्वं न स्यात्। तत्र णत्वसिद्ध्यर्थं हयवरट् इत्यत्र हकारस्य ग्रहणं कृतं वर्तते। एवम् अवगतं का? एवमेव अनन्तरं हल् इति सूत्रे अपि अन्त्ये विद्यमान हल् इति सूत्रं वर्तते। तत्रापि हकारस्य ग्रहणं कृतं वर्तते। तत् किमर्थम् इति चेत्, इदानीम् उदाहरणार्थम् अधुक्षत् इति किञ्चित् रूपं, दुहप्रपूरणे इति धातुः। दुहप्रपूरणे इति धातोः लुङ्लकारे लुङ्लकारः वर्तते। दुहु त् इति, दुहु ति इति वर्तते। इतश्च इत्यादि सूत्रेण तत्र इकारः गत्वा अनन्तरं दुहु ति त् इति भवति। त् तत्र अकारः भवति आदौ। अनन्तरम् अदुः त् इत्यवस्थायां यद्यपि तत्र किं भवति? सिच् भवति। तत्र सिच् लुङ्लकारे सिच् प्रत्ययः आगच्छति। परन्तु तत्र किं भवति चेत्, तत्र किं भवति? शल युगुपदात् अनिटः क्षः इति सूत्रं वर्तते। शल युगुपदात् अनिटः क्षः इति किञ्चित् सूत्रं। तत्र
सिचं बाधित्वा क्सा इति प्रत्ययः भवति। क्सा इति प्रत्यये सति तत्र किं वक्ति शल इगुपदात्, शल इगुपदात् अनिटः क्षः इति। शल् वर्णः यदि भवति इगुपदात् शलः ಅಂದರೆ ಶಲ್ ವರ್ಣಃ ಯದಿ ಭವತಿ ತಸ್ಮಾತ್ ಪರೇ ಕ್ಸ ಇತಿ ಪ್ರತ್ಯಯಃ ಭವತಿ ತಥಾ ಚ ಅದುಕ್ಷತ್ ಇತಿ ರೂಪಂ ಸಿದ್ಧ್ಯತಿ ಪರಂತು ಯದಿ ಶಲ್ ವರ್ಣೇಷು ಹಕಾರಸ್ಯ ಗ್ರಹಣಂ ನ ಭವತಿ ಚೇತ್ ಶಲ್ ಇತಿ ವರ್ಣಃ ತತ್ರ ಶಲ್ ವರ್ಣೇಷು ಹಕಾರಸ್ಯ ಗ್ರಹಣಂ ನ ಭವತಿ ಚೇತ್ ತರ್हि ದುಹು ಇತಿ ಅದುಹು ಇತ್ಯತ್ರ ಹಕಾರಃ ವರ್ತತೆ ತಸ್ಮಾತ್ ಪರೇ क्षप्रत्ययः न स्यात् तथा च अदुक्षत् इति रूपं न सिद्ध्येत् इति तत्र आक्षेपः भवति। तन्निवारणार्थं हल् इति सूत्रे अपि किं कर्तव्यम् अर्थात् शल् मध्ये अपि हकारस्य पाठः आवश्यकः। तदर्थं हल् इति सूत्रेपि द्विवारम् अर्थात् प्रथमं हयवरट् इत्यत्र हकारस्य एवं हल इत्यत्रापि हकारस्य ग्रहणं कृतं वर्तते इति अभिप्रायः। अवगतं वा? अवगतमिति मन्ये। अहम् अधिकपाठं न करोमि, कुतः अद्य चिन्तनं नोक्तवन्तः भवन्तः, तदर्थं श्वः पुनः पाठं करोमि। चिन्तनानन्तरं वदामि अहं। भवतु हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्।